ओम दिव्य वस्त्र दिव्य देहा नानालंकार भूषितः वसुधार महाभागः ବର୍ଷନ୍ତୁ ସନ୍ତା ବସମାଦେବତେଭ୍ୟೋ। ଆମର ଭାଇମାନେ ଅଛନ୍ତି। ସାର୍, ନମସ୍କାର, ନମସ୍କାର। ଏ ଚାଟନି, ଖଟା, ମିଷ୍ଟାନ୍ନ ସବୁ ଚାଲିଛି। ଏ ନମସ୍କାର। ଏଇଟା କ୍ଷୀରି ପୁରା ଅଧା ଅଧି ହେଇଗଲା, ଆଉ ଟିକେ ବାକି ଅଛି। ପୁରା ବି ପୂଜା ଅଧା ଅଧି, ରସ ବି ଅଧା ଅଧି ହେଇଛି। काश्यपस्य गोत्रस्य श्रीमान श्रीमतः सागरं मृदुमान् पत्न्यः छन्दस्तेभ्यः उभदाम्पत्य पूर्वसङ्कल्पित अभीष्टसिद्धिफलप्राप्तिकामनार्थ अद्य इष्टकामया श्री विश्वपूजापूर्वक वंशविशदगोत्रय नान्यस्थाने नमो काश्यपक्षेत्रस्य अस्मत् पितामह प्रपितामह प्रपितामह। जगन्नाथमोहस्य अमो काश्यपश्योत्री अस्मत् पितामही प्रपितामही वृद्ध प्रपितामहिनः। যমুনা দেব্যে। কাশ্যপাদিনানাগোত্রেভ্য अस्मत् मातामह प्रमातामह वृद्ध प्रमातामह जमुनाथोक्तस्य रामचन्द्रस्य भूतलय अस्मत् मातामही प्रमातामही वृद्ध प्रमातामही पार्वती देवे सावित्री देवे यदा नान्त्रैमानि संगोष्ठ्य प्रदप्रीतिप्राप्तार्थे दीपधूपान्ते आद्यमुनि सुधा नैवेद्य संस्कार गुप्तः भीषण प्रोक्षण स्तैव तारणमुद्रा महामुद्रा परगणानि गृहस्य श्री दुर्गा माधर्म एषो नानाविधम् अमृत नैवेद्यं सदा नैवेद्यं प्राणै स्वापनै स्वापनै स्वाव्यानै स्वा समनै स्वा मुखवास ताम्रप्रान्ते आचमन्य सदा। ओम श्री सर्वमंगलमांगल्ये वरेण्य वरदां शुभमो नारायण नमस्कृत्य सर्वकर्म करते। ओम श्री धीमहि स्वाहा। ओम श्री धीमहि देव श्री धीमहि प्रचोदयात् स्वाहा। ओम श्री धीमहि देव श्री धीमहि प्रचोदयात् स्वाहा। ओम श्री धीमहि देव श्री धीमहि प्रचोदयात् स्वाहा। इदं विश्वकर्माय नमः। ओम श्री धीमहि देव श्री धीमहि तन्नो विश्वकर्मा प्रचोदयात् स्वाहा। इदं विश्वकर्माय नमः। ओम श्री धीमहि देव श्री धीमहि तन्नो विश्वकर्मा।